Gurupyo Namaha. Welcome to your Divine Prayers channel. Learn chanting Sanskrit sloka with ease. The link for the previous parts is given in the description box. Today we will be chanting Srimad Bhagavad Gita. The Bhagavad Gita encourages us to live life with purity, strength, discipline, honesty, kindness, and integrity in order to find our purpose and to live it fully. 11th chapter Vishwarupa Darshana Yoga, that is, Yoga of the vision of the universal form. One who reads will get victory. Arjuna Uvacha Madanu Grahaya Paramam Guhyam Madhyatma Sangnitam Yatva Yoktam Vachastena Mohoyam Vigato Mama. Arjuna Uvacha Madanu Grahaya Paramam Guhyam Madhyatma Sangnitam Yatva Yoktam Vachastena Mohoyam Vigato Mama. Arjuna Uvacha Madanugrahaya Paramam Guhyam Madhyatma Sangnitam Yatvayoktam Vachastena Mohoyam Vigato Mama. Bhavapyayau hi bhutanam shrutau vistarasho maya tvattaha kamala patraksha mahatmya mapi chavyayam. Bhavapyayau hi bhutanam shrutau vistarasho maya tvattaha kamala patraksha mahatmya mapi chavyayam. Bhavapyayau hi bhutanam shrutau vistarasho maya tvattaha kamala patraksha mahatmya mapi chavyayam. Evameta dhyathatha tvamatmanam parameshwara drashtu michhami te rupa maishwaram purushottama. Evameta dhyathatha tvamatmanam parameshwara drashtu michhami te rupa maishwaram purushottama. Evametadhyathatvamatmanam parameshwara drashtumichhami te rupa maishwaram purushottama. Manyase yadi tacchakyam maya drashtu miti prabho yogeshwara tato me tvam darshayatmana mavyayam. Manyase yadi tacchakyam maya drashtu miti prabho yogeshwara tato me tvam darshayatmana mavyayam. Manyase yadi tacchakyam maya drashtumiti prabho yogeshwara tato me tvam darshayatmanamavyayam. Shri Bhagavan Uvacha
पश्य मे पाथ रूपाणि शतशोऽथ सहस्रशः नानाविधानि दिव्यानि नानावर्णाकृतीनि च। श्रीभगवानुवाच पश्य मे पाथ रूपाणि शतशोऽथ सहस्रशः नानाविधानि दिव्यानि नानावर्णाकृतीनि च। श्रीभगवानुवाच पश्य मे पादरूपाणि शतशोऽथ सहस्रशः नानाविधानि दिव्यानि नानावर्णाकृतीनि च। पश्यादित्यान् वसून् रुद्रानश्विनौ मरुतस्तथा बहून्यदृष्टपूर्वाणि पश्याश्चर्याणि भारत। पश्यादित्यान् वसून् रुद्रानश्विनौ मरुतस्तथा बहून्यदृष्टपूर्वाणि पश्याश्चर्याणि भारत। पश्यादित्यान् वसून् रुद्रानश्विनो मरुतस्तथा बहून्यदृष्टपूर्वाणि पश्याश्चर्याणि भारत। इहैकस्तं जगत्कृत्स्नं पश्याद्य सचराचरं मम देहे गुडाकेश यश्चान्यद् द्रष्टुमिच्छसि। इहैकस्तं जगत्कृत्स्नं पश्याद्य सचराचरं मम देहे गुडाकेश यश्चान्यद् द्रष्टुमिच्छसि। इहैकस्तं जगत्कृत्स्नं पश्याद्य सचराचरं मम देहे गुडाकेश यश्चान्यद् द्रष्टुमिच्छसि। न तु मां शक्यसे द्रष्टुमनेनैव स्वचक्षुषा दिव्यं ददामि ते चक्षुः पश्य मे योगमैश्वरम्। न तु मां शक्यसे द्रष्टुमनेनैव स्वचक्षुषा दिव्यं ददामि ते चक्षुः पश्य मे योगमैश्वरम्। न तु मां शक्यसे द्रष्टुमनेनैव स्वचक्षुषा दिव्यं ददामि ते चक्षुः पश्य मे योगमैश्वरम्। सञ्जय उवाच एवमुक्त्वा ततो राजन् महायोगेश्वरो हरिः दर्शयामास पार्थाय परमं रूपमैश्वरम्। सञ्जय उवाच एवमुक्त्वा ततो राजन् महायोगेश्वरो हरिः दर्शयामास पार्थाय परमं रूपमैश्वरम्।
सञ्जय उवाच एवमुक्त्वा ततो राजन् महायोगेश्वरो हरिः दर्शयामास पार्थाय परमं रूपमैश्वरम् अनेकवक्त्रनयन मनेकाद्भुतदर्शनम् अनेकदिव्याभरणं दिव्यानेकोद्यतायुधम् अनेकवक्त्रनयन मनेकाद्भुतदर्शनम् अनेकदिव्याभरणं दिव्यानेकोद्यतायुधम् अनेकवक्त्रनयन मनेकाद्भुतदर्शनम् अनेकदिव्याभरणं दिव्यानेकोद्यतायुधम् दिव्यमाल्याम्बरधरं दिव्यगन्धानुलेपनं सर्वाचर्यमयं देवमनन्तं विश्वतोमुखम् दिव्यमाल्याम्बरधरं दिव्यगन्धानुलेपनं सर्वाचर्यमयं देवमनन्तं विश्वतोमुखम् दिव्यमाल्याम्बरधरं दिव्यगन्धानुलेपनं सर्वाचर्यमयं देवमनन्तं विश्वतोमुखम् यदक्षरपदभ्रष्टं मात्राहीनं तु यत् भवेत् तत्सर्वं क्षम्यतां देव नारायण नमोऽस्तु ते। विसर्ग बिंदु मात्राणि पद पादाक्षराणि च न्यूनानि चातिरिक्तानि क्षमस्व परमेश्वर अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्य भावेन रक्ष रक्ष नारायण। यदक्षरपदभ्रष्टं मात्राहीनं तु यद्भवेत् तत्सर्वं क्षम्यतां देव नारायण नमोऽस्तु ते। विसर्गबिन्दुमात्राणि पदपादाक्षराणि च न्यूनानि चातिरिक्तानि क्षमस्व परमेश्वर अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्ष रक्ष नारायण। Let's chant together Hare Krishna Mahamantra 3 times for the welfare of all living beings. Hare Krishna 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 Hare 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 Rama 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 Hare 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 Krishna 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 Hare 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 Rama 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 Hare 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 Krishna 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 Hare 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 Rama Rama Rama
Hope you could follow along with me in chanting this sloka. More in queue. If you enjoyed this video, please like, share and click on the bell icon to subscribe and show your support.